पत्राचार द्वारा संस्कृतम् इति पाठ्यक्रमस्य प्रवेशः इति पुस्तकस्य अनुशिक्षणे स्वागतम्। अद्य वयं चतुर्थपाठस्य द्वितीयं भागं पठामः। अस्मिन् भागे सकर्मक अकर्मक क्रियापदानां विषये पठामः। किं कर्तृपदं, किं कर्मपदं, किं च क्रियापदं इति विषये अपि ज्ञास्यामः। वयं वाक्यानि पठितवन्तः, यथा छात्रः पठति, बालः पश्यति, बालिका पिबति। अत्र छात्रः, बालः, बालिका इति कर्तृपदानि सन्ति। पठति, पश्यति, पिबति इति क्रियापदानि सन्ति। अधुना अहं मध्ये एकैकं पदं योजयामि, तदा वाक्यानि एवं भवन्ति। छात्रः पुस्तकं पठति, बालः चित्रं पश्यति, बालिका दुग्धं पिबति। अत्र कर्तृपदानि तथैव सन्ति, क्रियापदानि अपि सन्ति, तेषां मध्ये नूतनपदानि सन्ति। पुस्तकं, चित्रं, दुग्धम् इति एतानि पदानि कर्मपदानि सन्ति। क्रियापदम् इत्युक्ते किम्? यत् पदं कर्तुः कार्यं सूचयति तत्पदं क्रियापदं भवति। क्रिया द्विधा भवति, सकर्मकक्रिया, अकर्मकक्रिया। एतस्मिन् विषये विस्तरेण पठामः। अत्र कानिचन वाक्यानि सन्ति। बालकः पठति, बालकः लिखति, बालकः खादति, बालकः हसति, बालकः धावति, बालकः निद्राति। अत्र पठति, लिखति, खादति, हसति, धावति, निद्राति इति क्रियापदानि सन्ति। अधुना अहं प्रश्नं करोमि, बालकः किं पठति इति। तदा उत्तरं लभ्यते पुस्तकम् इति। अर्थात् अत्र कर्मपदम् अस्ति पुस्तकम् इति। अतः पठति इति क्रियापदं सकर्मकक्रियापदम् अस्ति। बालकः लिखति इत्यत्र प्रश्नं कुर्वन्तु, बालकः किं लिखति? बालकः लेखनं लिखति, बालकः कथां लिखति इत्यादिरूपेण उत्तरं लभ्यते किल। अतः लिखति इति क्रियापदम् अपि सकर्मकम् अस्ति। बालकः खादति इत्यत्र प्रश्नं कुर्वन्तु, बालकः किं खादति? उत्तरं लभ्यते, बालकः फलं खादति, अन्नं खादति, रोटिकां खादति इत्यादिरीत्या। अतः खादति इति क्रियापदं सकर्मकक्रियापदम् अस्ति। यां क्रियाम् उद्दिश्य किम् इति प्रश्नस्य उत्तरं लभ्यते, सा क्रिया सकर्मकक्रिया भवति। अधुना एतानि वाक्यानि अवलोकयन्तु। बालकः हसति, बालकः धावति, बालकः निद्राति। अधुना प्रश्नं करोमि, बालकः किं हसति? एतस्य प्रश्नस्य उत्तरं नास्ति एव, अतः कर्मपदं नास्ति। बालकः किं धावति? अस्य प्रश्नस्य अपि उत्तरं नास्ति, अतः कर्मपदं नास्ति। बालकः किं निद्राति? एतस्य प्रश्नस्य अपि उत्तरं न लभ्यते, अतः कर्मपदं नास्ति। किं हसति, किं धावति, किं निद्राति इति प्रश्नानाम् उत्तरमेव न भवति, अतः हसति, धावति, निद्राति इति क्रियापदानि अकर्मकक्रियापदानि सन्ति।
एवं यस्य क्रियापदस्य कर्मपदं न भवति तत् अकर्मक क्रियापदं भवति। सामान्यतया कर्मपदस्य ज्ञानार्थं क्रियापदं उद्दिश्य किम् इति प्रश्नः क्रियते। अत्र अवधातव्यः अंशः एवम् अस्ति यत् किम् इत्यस्य स्थाने कम्, कौ, कान्, काम, के, काः, किम्, के, कानि इत्यादि प्रश्नाः भवितुं शक्यन्ते। एतानि किम् इति शब्दस्य पुल्लिङ्गे, स्त्रीलिङ्गे, नपुंसकलिङ्गे च द्वितीया विभक्तिरूपाणि सन्ति। एतस्य निर्णयः सन्दर्भानुसारं करणीयः भवति। यथा आरक्षकः कं ताडयति, आरक्षकः चोरं ताडयति, शिवः कां परिणयति, शिवः पार्वतीं परिणयति, शिक्षकः कान् पाठयति, शिक्षकः छात्रान् पाठयति, शिक्षिका कौ पाठयति, शिक्षिका बालकौ पाठयति। अधुना वाक्यानि दृष्ट्वा क्रियापदम् अकर्मकं वा सकर्मकं वा इति परिशीलयामः। नाविकः नौकां चालयति, भटः अश्वात् पतति, धेनुः दुग्धं ददाति, छात्रः गुरुं नमति, लेखकः कथां लिखति, महिला फलं खादति, शिक्षकः पुस्तकं अन्विषति, शिशुः दुग्धं पिबति, महिला शाटिकां क्रीणाति, युवकः गीतं गायति, पादपः एधते, वृद्धः मोदते, वृक्षः अस्ति। एतेषु चालयति, ददाति, नमति, लिखति, खादति, अन्विषति, पिबति, क्रीणाति, गायति इत्येतानि सकर्मकक्रियापदानि सन्ति। भटः अश्वात् पतति, पादपः एधते, वृद्धः मोदते, वृक्षः अस्ति। एतेषु पतति, एधते, मोदते, अस्ति इत्येतानि अकर्मकक्रियापदानि सन्ति। अस्य तात्पर्यम् इदं भवति, कासुचित् क्रियासु विषयः उपस्थितः भवति, कासुचित् क्रियासु विषयः उपस्थितः न भवति। यत्र कर्मपदम् उपस्थितं भवति तत् क्रियापदं सकर्मकं भवति, यत्र कर्मपदम् उपस्थितं न भवति तत् क्रियापदम् अकर्मकं भवति। एतावता वयं चतुर्थपाठस्य द्वितीयं भागं पठितवन्तः। अग्रिमे पाठे पुनः मिलामः। धन्यवादः।